मनोहराय मामकाभिप्रदाय कोसवेशाय मन्दहासदासपोषकाय वासवादिविनदसरमङ्गलं जया रामचन्द्राय जनक जजा मनोहराय मामकाभिप्रदाय महितमङ्गलम् सार्वकुङ्कुमापेतचन्दनादिचर्चिताय हारकटकशोभिता भूरिमङ्गलम् रामचन्द्राय जनकराजता मनोहर मामकाभिष्टदाय महितमङ्गलम् देवके पुत्राय देवदेवोत्तमाय थापजटगुरुवराय भव्यमङ्गलम् रामचन्द्राय जनकराजता मनोहर मामकाभिष्टदाय महितमङ्गलम् रामदास मृदुलहृदयता मनस निवासाय स्वामी भद्रगिरिवराय सर्वमङ्गलम् रामचन्द्राय जनक मनोहराय मामकाभिष्टदाय महितमङ्गलम् मामकाभिष्टदाय महितमङ्गलम् जय मामकाभिष्टदाय महितमङ्गलम् नित्यमङ्गलानि भवन्तु सन्ततं श्रीरस्तु समस्त सन्मङ्गलानि भवन्तु कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम् मङ्गलं कोसलेन्द्राय महनीयगुणात्मने चक्रवर्तितनूजाय सार्वभौमाय मङ्गलम् कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि भवं भवानी श्रीमद्रमारमण गोविन्द नमः पार्वतीपदये दाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्रः प्रचोदयात् महादेव्यै च विद्महे रामपत्न्यै च धीमहि तन्नः सीता प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो